ദശകം 72 അക്രൂരന്റെ ഗോകുലയാത്ര. कंसोदनारदगिराव्रजवासिनं त्वाम् आकर्ण्यदीर्णहृदयः स हि गान्धिनेयम् आहूय कार्मुकमखचलतो भवन्तम् आनेतुमेन महिनो दहिनादशायिन् अक्रूर एष भवदं कृपरश्चिदाय त्वदर्शनाक्षममनाक्षिदिबालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्वाम् आनन्दभारमधिभूरितरं बभार सोऽयं रथेन सुकृति भवतो निवासम् गच्छन्मनोरथगणास्त्वयि धार्यमाणान् आस्वादयान् मुहुरपाय भयेन दैवं सम्प्रार्थयान् पदिन किञ्चिदभिव्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूय क्रमादिविवशन् भवदङ्घ्रिपूतं वृन्दावनं हरविरिञ्ज सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दद भवद्विहृदि स्थलानि पुंसुष्ववेष्टद भवच्चरणाङ्गितेषु किं ब्रूमहे बहुजना हि तदाभिजाताः एवं तु भक्तितरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावर्ददर्श पशुदोहविलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्दं भूमन् भवन्दमयमग्रजवन्दमन्दः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्दं सायन्दनाप्लव विशेष विविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नादिप्रपञ्चधृतभूषणचारुवेशौ मन्दस्मितार्द्रवदनौ स युवां ददर्श दूराद्रदात् समवरुह्य समन्दमेन उत्थाप्य भक्तकुलमौलिमधोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोदगृहं निनेद नन्देन साकममिताधरमर्चयेत्वा तं यादवं तदुदितां निशमय्य वार्तां गोवेषु भूपति निदेशगतां निवेद्य नानाकदाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुद चन्द्रभगागृहे नु राधागृहेणु भवने किमु मैत्रविन्दे धूर्तो विलम्बद इति प्रमदाभिर्मुच्चैः आशङ्कितो निशिमरुत्पुरनादपाय सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।